तो आचरण कुर्मः। ॐ विश्वानि देवः सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानुघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमस्य स्वर्गवर्गस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अध्ययनं कुर्वन्तः स्मः। अस्माकं क्रमे अत्र ऊनचत्वारिंशः पाठः अथवा 29 पाठः गतपाठः प्रवृत्तः। तत्र कार्तिकेयस्य केषुचित् नामसु कार्तिकेयो महासेनः शरजन्मा षडाननः पार्वतीनन्दनस्कन्दः सेनानीरग्निभूर्गुहः इमानि नामानि पठितानि व्युत्पत्तिविचारसहितानि। इदानीं तावत् न न न गते पाठे तु बाहुलेयस्तारकद्विज विशाखः शिखिवाहनः षाण्मातुलः शक्तिधरः कुमारः क्रौञ्चदारुणः इति क्रौञ्चदारणः इति गते पाठे एषः श्लोकः पठितः। प्राक्तनः श्लोकः तु विगतपाठे पठितः। तत्र समूहे कुमारशब्दस्य विषये अपि रजनीशवर्यस्य प्रश्नः आसीत्। तत्रापि विचारः प्रवृत्तः। तत्र प्रयत्नः कृतः समाधानाय वंशीवर्यया अपि सम्यक् उत्तमः प्रयत्नः। अन्ततः तत्र किमर्थम् अस्य अदन्तत्वनिर्देशः चुरादिगणे क्रियते तद्विषये काचित् युक्तिः प्रदर्शिता। नाग्लोपि शास्वृताम् इति ह्रस्वस्य निषेधार्थम् अग्लोपित्वम् अस्य धातोः अपेक्षितमिति कारणात् अदन्तत्वम् अत्र भगवता धातुपाठकारेण पाणिनिना कृतम्। अस्तु, ते विषयाः च कदाचित् तत्सम्बद्धं प्रकरणं यदि कौमुद्यां पठितं भवति तदा अवगतं भवति। अन्यथा सद्यः तत्र बहु अगाधतया प्रवेष्टव्यस्य अपेक्षा नास्ति। डीप्ली प्रवेशः मास्तु। अस्तु, प्रश्नानुसारं तु अवश्यं चर्चा शक्या एव। इदानीं तावत् अस्माकं वा क्षम्यतां महोदय। आम् अस्य श्लोकस्य अनन्तरम् अन्यत् श्लोकमस्ति किल, शृङ्गी भृङ्गी ऋटिस्तुङ्गी। तथा वा? एकक्षणम् एकक्षणम्। हा, एकवारं पश्य, यतोहि तत्र अमरकोश अष्टाध्यायी मध्ये पश्यन्ति अस्मि। तद् नास्ति वा, पाठभेदः पुस्तके नास्ति वा? पाठभेदः भवितुमर्हन्ति। अत्र तु ओ एवं वा, अस्तु न दृश्यते। अस्तु, चिन्ता मास्तु महोदय, यत् मध्ये अस्ति अपि च अहमेकवारं मम सविधे यद् हार्ड् बुक् अस्ति तदपि पश्यामि। तत्र 41। सः प्रक्षिप्तांशः प्रक्षिप्तः एकः श्लोकार्धः दृश्यते मम एकत्र हार्ड् बुक् मध्ये। शृङ्गी अस्तु, भृङ्गी हा तदेव अस्ति तत्र सैट् मध्ये। दिग्देश्वर अतः Mhm. तस्यापि तत्र अन्तर्भावः कृतः स्यात्, परन्तु बहुत्र एतस्य अन्तर्भावः नास्ति। प्रक्षिप्तपङ्क्तौ तु अन्तर्भावः दृश्यते। अस्तु महोदय, चिन्ता मास्तु। अग्रे तु अधुना इन्द्रो मरुत्मान् मघवा
विडौजाः पाकशासनः वृद्धश्रवासुनासीरः पुरुहूतः पुरन्दरः इति एतं श्लोकमधुना पश्यामः तर्हि। एवञ्च तत्र अस्माकं क्रमे अमरकोशस्य प्रथमकाण्डस्य स्वर्गवर्गस्य एषः चत्वारिंशः पाठः च आरब्धः भवति। किं किं तत्र कथयति इति पश्यामः एकक्षणम्। एति प्रविशन्ति अस्तु। हा, इन्द्रस्य नामानि पठनीयानि अधुना अस्माभिः। पश्यन्तु कति इमानि प्रायः पञ्चविंशतिः, आम् न न, 35 सन्ति। तस्य 35 नामानि, एकं द्वे त्रीणि पद्यचतुष्टयेन पठिष्यन्ते। एकं पद्यमद्र अद्य पश्यामः। प्रथमं नाम तत्र इन्द्रः इति। आम्, तर्हि तद्विषये किं कथयति पश्यन्तु। इन्दति इति परमैश्वर्ये इति धातुः भवति। इति तेलुगु मध्ये तु इति अर्थात् एतद् इति खलु महोदय? आं महोदय, सत्यम्। इति उन्दि किमपि अस्तु। तर्हि इति परमैश्वर, अत्र तु एषः इदित् धातुः अस्ति। इकारस्य इत् संज्ञा भवति उपदेशे जननासिक इत् इदित्वात् अत्र नुमागमः भवति। इदितो नुम् धातोः अत इन्द इति जायते धातुः। ततः इन्दति इन्दतः इन्दन्ति इत्यादीनि रूपाणि भवन्ति। इन्दाञ्चकार इत्यादीनि लिडादिषु लिट् लकारादिषु रूपाणि भवन्ति। परमैश्वर्यार्थे एषः धातुः भवति, परमम् ऐश्वर्यम्। तस्मिन् अर्थे तर्हि इन्दधातोः एकम् उणादिसूत्रमस्ति, तस्य किञ्चिदत्र उल्लेखं करोति। एकक्षणम्। आम्, किञ्चिदुल्लेखं करोति। ऋज्रेन्द्र, समग्रं सूत्रमेवं भवति। ऋज्रेन्द्राग्रवज्रविप्रकुव्र कुव्रचुवक्षु रघुरभद्रोग्रभेरभेल शुक्रशुक्लगौरव म्रेरामालाः। एवम् एते तत्र रन् प्रत्ययान्ताः ऊनविंशतिशब्दाः तस्मिन् सूत्रे निपात्यन्ते। तेषु इन्द्र इत्यपि अस्ति। अतः इत्यादिना अनेन सूत्रेण रन् प्रत्ययः भवति। इन्द् रन्, रनः नकारस्य इति संज्ञा भवति, र एव अवशिष्यते। इन्द् र इन्द्रा इति जायते। ततः विभक्तिकार्ये कृते इन्द्रः इति रूपं तत्र सिद्धं भवति। नाम परमैश्वर्यम् अस्ति तस्य सविधे, अतः सः इन्द्रः वर्तते इति। अथवा परमैश्वर्यं करोति, कर्तरि रन् प्रत्ययः खलु। परमैश्वर्यं करोति यः सः इन्द्रः इति भवति। पौराणिककथासु स्वर्गलोकस्य राजा कश्चन देवेषु मुख्यः इन्द्रः इति उच्यते। वेदे तावत् इन्द्रशब्दः ईश्वरवाचकः एव इत्यपि अस्ति। अस्तु। हा, अग्रे किञ्चित् खण्डनम् अस्ति। मुकुटाचार्यः किमपि किमपि कथयति, तस्य खण्डनम् अस्ति। तत्सर्वं सद्यः न पश्यामः। अग्रिमः शब्दः मरुत्वान् इति अस्ति। सम्यक्। मरुतः सन्ति अस्य इति विग्रहः कृतः अस्ति। पश्यन्तु। हम्म? तर्हि मरुतशब्दः अग्रे आगमिष्यति। तत्र वयं आ, आ, वायोः अर्थे मृङ् प्राणत्यागे इति धातोः उत् प्रत्ययान्तं मरुतशब्दं पठिष्यामः। म्रियते प्राणी यस्य अभावात् सः मरुत् इति अग्रे व्युत्पत्तिः आगमिष्यति।
नाम प्राणी एकनिमेषं यावत् यदि वायुः नास्ति तर्हि साक्षात् लोकान्तरमेव गच्छति, मरणमेव भवति। अतः सः मरुत् भवति। मरुतौ मरुतः, मरुतः सन्ति अस्य। वायुदेवः तस्य राजभवने तिष्ठति, विविधाः वायवः तत्र वान्ति, प्रचलन्ति इति भावः। अतः मरुत् इति शब्दात् मतुप् प्रत्ययः भवति, तदस्यास्त्यस्मिन् इति मतुप् इति। मतुपः मत् अवशिष्यते, पकारस्य इति संज्ञा उकारः उच्चारणार्थः मत् इति अवशिष्यते। मरुत्वत्, मरुत् मत् इति स्थिते झायाः अनेन सूत्रेण मत् इति एतस्य मकारस्य वकारादेशो भवति। मरुत्वत् इति भवति। मरुत्वत् इति स्थिते झलाञ्जषोन्ते इत्यनेन मरुत् इति तकारस्य जष्ट्वेन दकारः प्राप्तः भवति। तथा चेत् मरुद्वत् इति स्यात्। यतः स्वादिष्व सर्वनामस्थाने इति सूत्रेण मरुत् एतस्य पदत्वं भवति, पदसंज्ञा भवति। पदसंज्ञाश्रितं झलाञ्जषोन्ते इति कार्यमत्र प्राप्तं भवति। परन्तु यदि जस्त्वमत्र स्यात् तर्हि तु मरुद्वत् इति अनिष्टं स्यात्, अपेक्षितं तु मरुद्वत् इति अस्ति। तदर्थं तत्र अष्टाध्याय्याम् उक्तम् उपायं कथयति तसौ मत्वर्थे इति। इति भत्वात् जस्त्वा भावः नाम तसौ मत्वर्थे इति न तकारान्तः सकारान्तः यः शब्दः वर्तते तस्मात् परतः मत्वर्थकः यदि प्रत्ययः वर्तते तर्हि तस्य तकारान्तस्य सकारान्तस्य वा भसंज्ञा भवति इति। तर्हि मरुत् इति तकारान्तः अस्ति एव, ततः परतः मत्वर्थकः प्रत्ययः मतुप् अपि अस्ति एव, अतः भसंज्ञा मरुतशब्दस्य जाता। भसंज्ञा च पदसंज्ञायाः बाधिका भवति। पदसंज्ञां प्रबाध्य प्रवर्तते इति कारणतः मरुत् इत्येतस्य शब्दस्य मतुप् प्रत्यये परतः पदसंज्ञा एव न स्थिता, पदसंज्ञायाः भसंज्ञया बाधः कृतः। अतः पदसंज्ञाश्रितं जस्त्वकार्यमपि न भवति, तकारस्य दकारोऽपि न भवति। तकारः तथैव तिष्ठति यथा आगतः आसीत्। अतः मरुतवत् इति शब्दः सिद्धः भवति। तद्वत् ततः भवत् शब्दस्य प्रथमाविभक्तेः एकवचने यथा भवान् इति रूपं भवति, तद्वत् मरुतवत् इत्येतस्य प्रथमाविभक्तेः एकवचने मरुत्वान् इति भवति। तत्र विभक्तिकार्यं भवति, यथा अत्वसन्तस्य च धातोः उपधः दीर्घः नुमागमः सलोपः इत्यादि इत्यादि। मरुत्वान् मरुतवन्तौ मरुतवन्तः एवं रूपाणि अत्र सिद्ध्यन्ति इति भावः। मन्ये स्पष्टं स्यात् भवताम्। यदि प्रश्नः वक्तुं शक्यते न अन्तेऽपि शक्यते। अग्रिमं शब्दं पश्यामः। आचार्य अत्र मरुत्वान् मतु प्रत्ययेन तस्य इन्द्रस्य आधीने एते मरुतः सन्ति इति अर्थः वा आम् अथवा आम्, सोऽपि अर्थः स्वीकर्तुं शक्यते। मरुतः सन्ति अस्य इति उक्तं खलु अत्र। मरुतः सन्ति अस्य मतुपः केचन अर्थाः उक्ताः सन्ति। यदा भवान् कौमुद्यां पठिष्यति अग्रे, अत्र पश्यतु अहं वदामि। तदस्यास्ति भाष्ये एकः श्लोकः अस्ति। तदस्यास्त्यस्मिन् इति मतुः तदस्यास्ति भूमनिन्दा इत्यादि अस्ति, पश्यतु। काशिकां कौमुद्यामपि अस्ति। हा। भूमनिन्दा प्रशंसासु नित्ययोगेति शायने संसर्गेऽस्ति विवक्षायां भवन्ति मतुवादयः। एते मतुवादयः प्रत्ययः भूम्नि नाम प्राचुर्यम्, आधिक्यम्। तत्र मतुः भवति गोमान्, निन्दायां न भवति कुष्ठी एषः, किं कर्म कृतवान्, कुत्र व्यभिचारं कृतवान्, अतः कुष्ठी जातः, निन्दा। ततः प्रशंसायां रूपवती कन्या, नित्ययोगे क्षीरिणो वृक्षाः, वटवृक्षे नित्यतया क्षीरं भवति, अतिशायने उदिरिणी कन्या,
गर्भाधानादितः परम् अत्यधिकम् उदरं यस्याः जातं यदा गर्भे शिशुः भवति तदा संसर्गे दण्डी छत्री दण्डः यस्य हस्ते अस्ति छत्रं यस्य हस्ते अस्ति सः संसर्गार्थकः अत्र इनि प्रत्ययः अस्ति मतुवर्थकः अस्ति विवक्षायाम् अस्ति इति एकम् अव्ययमपि अस्ति नाम भवति अस्ति सविधे विद्यमानम् अस्ति तदर्थे अपि मतुः भवति एवमेव अर्थाः भवन्ति तर्हि तत्र यथा भवता एतदुक्तं खलु नाम तस्य अधीने सन्ति इति यदि प्रसिद्धार्थः कः तत् अस्य अस्ति तत् अस्मिन् अस्ति नाम तत् नाम यत्किमपि तत् शब्देन प्रकृते मरुतः ग्राह्यः ते मरुताः अस्य सन्ति कस्य इन्द्रस्य सन्ति अथवा अस्मिन् सन्ति इन्द्रे इन्द्रस्य मध्ये सन्ति इन्द्रेऽपि स्युरेव यतः सोऽपि देवलोके श्वासं स्वीकुर्यात् प्रायः अस्य सन्ति इति नाम प्राधान्येन अर्थद्वयं तत् अस्य अस्ति तद् अस्मिन् अस्ति परन्तु तत्रापि सूक्ष्मतया अर्थविचारः कृतः अस्ति नाम एषु एषु अर्थेषु मतुप् भवति इति भावः तर्हि अत्र भूम्नि नाम भृशं तत्र वायवः सन्ति अधिकाः वायवः सन्ति इत्यर्थः अपि स्वीक्रियते कर्तुं शक्यते निन्दार्थः तु न स्यात् प्रशंसार्थः अपि कदाचित् स्यात् पश्यन्तु इन्द्रस्य सविधे तु वायवः एव सन्ति नाम इन्द्रस्य तथा आ, वर्चस्वम् अस्ति यत् वायुदेवः तस्य तत्र वर्तते प्रशंसार्थः अपि स्वीकर्तुं शक्यते नित्ययोगविवक्षा अस्ति चेत् तथापि शक्यते सर्वदा नित्यतया तेन सह वायुदेवः तु तिष्ठति एव अतिशायनार्थेपि कदाचित् स्वीकर्तुं शक्यते अधिकः वायुः तत्र भवति विवक्षाधीनं तद् भवति संसर्गः विवक्षानुरूपम् अस्ति अस्ति विवक्षायां नाम एतद् अधिकं युक्ततरम् इति चिन्तया नाम तत्र अस्ति सः कः वायुः वायवः तत्र विद्यमानः सन्ति अतः कथञ्चित् तत्र प्रशंसादि अर्थं स्वीकृत्य एते अर्थाः भवितुम् अर्हन्ति यद् अर्थः यः अर्थः भवता विवक्षितः सः अर्थः अपि भवितुम् अर्हति यत् मरुतः तस्य अधीने सन्ति अथवा तत्र वर्तमानः सन्ति कथञ्चिदपि शक्यते अर्थस्वीकारः अस्तु आचार्य धन्यवादः। ऋषि महोदय वदतु महोदय मारुतिः इति तु अपि भवति न तदेव तत्तु मारुतशब्दः अस्ति ओ एवं मारुतस्य मारुतशब्दस्य मारुतः अकारान्तः शब्दः वायोः अर्थे सोऽपि अस्ति मरुदेव मारुतः इति प्रायः तत्र स्वार्थे अणप्रत्ययः भवति हम्म, आ, तस्मिन् अर्थे एव भवति वा अस्मिन् अर्थे यत् अस्ति मरु तस्मिन् अस्ति इति मतु प्रत्ययविधानमेव भवति वा न न तथा तत्र तु मरुत एव मारुतः स्वार्थे अणप्रत्ययः भवति नाम हम्म, वायुरेव इत्यर्थः मारुतस्य अपत्यम् इत्यर्थे हम्म, अतः इत्यनेन इय प्रत्ययान्तः तथितः मारुतिशब्दः सिद्धः भवति यथा दशरथस्य अपत्यं दाशरथि दाश तथितप्रत्ययः दक्षस्य अपत्यं दाक्षिः हम्म, इत्यादिवत् तथा मन्ये अस्तु महोदय ततः मघवा इति अस्ति तद्विषये किं कथयति पश्यामः मह्यते पूज्यते महपूजायाम् इति धातुः भवति अत्र अपि एकम् उणादिसूत्रं भवति तस्य किञ्चित् अत्र निर्देशं कृतवान् अस्ति किमस्ति श्वश्रूक्षन् श्वश्रूक्षन् अनादिषु श्वश्रूक्षन् न कथम् एतत् सूत्रं स्यात् श्वश्रूक्षन् उणादि 1159 पश्यामः एकवारं विस्मरामि श्व माघ इत्येव करोमि वा टैप् हा श्वन्नु हा नु अस्ति तत्र प्रिण्ट् दोषकारणात् सम्यक् न दृश्यते श्वन्नुक्षन् पूषन् प्लीहन् क्लेदन् स्नेहन्
मूर्धन मज्जन्नर्यमन् विश्वप्सन् परिजन् मातरिश्वन्मघवन्निति। पश्यन्तु अत्र मघवन् इत्यपि अस्ति। तर्हि कनिन् प्रत्ययान्ताः एते शब्दाः निपात्यन्ते इति अत्र पश्यन्तु व्याख्याता अधुना किं कथयति। हा, शन्नुक्षन् इत्यादिना मघवन् इति निपातितम् इति। तत्र किमित्युच्यते, एतदस्ति खलु निपातनविषये भवन्तः जानीयुः। सिद्धप्रक्रियस्य निर्देशः निपातनम् नाम साक्षात् शब्दः सिद्धः सूत्रे पठ्यते, तत्र किमपि प्रकृतिप्रत्ययादि विचारः विशेषेण न क्रियते। किं किं निपातितमिति वयं तु विचारं कुर्मः, परन्तु सूत्रकाराः तथा तत्र साक्षात् यस्य शब्दस्य पृथक् व्युत्पत्तिं न प्रदर्शयन्ति, साक्षात् तं शब्दं सिद्धम् एव प्रदर्शयन्ति सूत्रे पठित्वा। सः शब्दः निपातनम् इति उच्यते। कौमुद्याम् असकृत् चर्च्यते। हा, तर्हि एतेन एषः शब्दः निपातितः भवति। यथा राजन् एतस्मात् राजा इति सिद्ध्यति खलु विभक्तिकार्यं कृत्वा, तद्वत् मघवन् एतस्मात् मघवा मघवानो मघवानः राजा राजानो राजानः इतिवत् मघवा शब्दः सिद्धः भवति। तर्हि अत्र तद् मह धातोः कनिन् प्रत्ययः भवति। मह कनिन्, कनिन् एतस्य अन् अवशिष्यते, मह अन्। पुनः अत्र हकारस्य घकारः, मध्ये वकारस्य आनयनम् इत्यादिकम् एतत् सर्वमपि निपातनेन सिद्धं भवति। अत्र विशेषेण सूत्रं न चिन्तनीयं। तर्हि घकारः कुतः आगतः, वकारः कुतः आगतः, न। निपातनं मीन्स् लैक् रेडिमेड् क्लोत्। वयम् आपणं गच्छामः, भोः मम शरीरस्य परिमापनमिदं भवति, ऊरुकं ददातु, युतकं ददातु, तत्र सिद्धं भवति रेडिमेड्। सः आनीय ददाति, टकाटक् चलोति, स्वीकरोतु, गच्छतु। अन्ये व्युत्पन्नाः शब्दाः तु ते तु तादृशाः भवन्ति यथा वस्त्रमपि स्वीकरणीयम् आपणात्, सौचिकस्य सविधे गन्तव्यं, टेलर् सविधे, परिमापनं दातव्यं, पुनः सः निर्मास्यति, पुनः मासाभ्यन्तरे निर्माय ततः परम् अथवा 15 दिनेषु दास्यति निर्माय, तदा गत्वा वस्त्रं सिद्धं भविष्यति। अतः सः व्युत्पत्तिपक्षः। अव्युत्पत्तिपक्षः नाम साक्षात् रेडिमेड् वस्त्राणि यथा सन्ति, सिद्धः शब्दः साक्षात् पठित्वा साक्षात् सूत्रे पठ्यते सूत्रकारैः, स्वीकुर्वन्तु एषः शब्दः एवमेव स्वीक्रियते, तत्र व्युत्पत्त्यादि विचारः न करणीयः। अतः निपातनं तदुच्यते। तद् क्रमेण व्याकरणपठनसमये आगच्छति, तत्र सन्धिप्रकरणादारभ्य निपातनचर्चा भवति। अत्रापि मया किञ्चित् उक्तमेव। हाँ, तर्हि मघवा इन्द्रः, अग्रे अस्ति बिडौजाः इत्यपि तस्य नाम अस्ति। तद्विषये किं कथयति पश्यामः। बिडौजाः, अत्र आगच्छन्तु पश्यन्तु। विडभेदने, भेदनार्थकः एतत् धातुः एषः भवति। भिद्रविदारणे प्रायः अस्ति धातुः। तदर्थे विड् धातोः डकारान्त एषः धातुः, अकारस्य इति संज्ञया लोपः भवति, विड् इति। इगुपध इगुपधज्ञा प्रीकिरः कः इति अष्टाध्याय्याः एकं सूत्रमस्ति, तेन क प्रत्ययः भवति। विड् क, क प्रत्ययस्य ककारस्य इति संज्ञा भवति, अकारः अवशिष्यते, विड् अ। पुगन्तलघुपदस्य चैतन्येन लघुपदगुणः भवति, वे न लघुपदगुणः प्राप्तः भवति, परन्तु क्ङिति च, अत एव एषः कित् कृतः। क्ङिति च इत्यनेन निषेधे सति विड, विड् इति इकारः तथैव तिष्ठति, विड् अ, क प्रत्ययस्य अ अस्ति, विड इति जायते। विडं नाम भेदकम्, नाम भिदिर्विदारणे, प्रायः सम्यगेव स्मरन् अस्मि अहं, पश्यामः एकवारं। छिदिर्द्वैधीकरणे भिदिर्विदारणे, एवं खलु धातुपाठः। प्रायः महोदय। भिदिर्
बिदिर न भिदिर। आम्। श- सम्यक् विदारणे। सम्यक्, टु कट् टु ब्रेक् टु डिवैड् इत्यादि इत्यादि। सम्यक् आगच्छन्ति। किं कृतवान् तत्र पीडा? हा? पीडौ जसा इत्युक्ते तद् कस्य तद् भेद? तद् उच्यम् इतोपि न जातम्। अत्र उच्यमानम् अस्ति अग्रे समग्रव्युत्पत्ति बिडौजाः इति तस्य नाम खलु एकं, तस्य व्युत्पत्तिः आरब्धः अस्ति। अतः विडं भेदकम् ओजः अस्य। भेदकं नाम विदारकम्। ओजः किं भवति? ओजः भवति बलम्। उब्ज धातोः तत्र सिद्ध्यति ओजशब्दः। तत्र असुन् प्रत्ययान्त ओजस् इति भवति। तद् वयम् अग्रे पठिष्यामः यदा यथाक्रमम् ओजस शब्दः आगमिष्यति। ओजः एतस्य अर्थः भवति बलम्। नाम भेदकम् ओजः अस्ति अस्य। भेदकं नाम विदारकं। नाम दैत्याः यदा पुरतः भवन्ति तदा तथा रीत्या स्वकीयं बलं प्रदर्शयति, तेषु भेदः जायते, विदारणं जायते, नाशः जायते इति। परन्तु कदाचित् पुराणेषु शृणुमः यत् तथा कश्चन राक्षसः दैत्यः कठोरं तपः करोति, ब्रह्मणः सकाशात् शिवसकाशात् वा वरं प्राप्य पुनः देवान् पीडयति। तदा तु इन्द्रः अपि धावति। तदा सः बिडौजाः प्रायः न भवति। एवं प्रसङ्गाः भवन्ति, परन्तु आधिक्येन तु सः राक्षसानां हन्ता इत्येव दृश्यते, श्रूयते। अस्तु, अतः सः तर्हि बिड ओज ओजस्। ओजस् इति नपुंसकलिङ्गशब्दः। ओजः ओजसि ओजांसि। बिड ओजस् इति स्थिते तत्र वृद्धिः भवति, वृद्धिरेचि बिडौजस्। ततः पुल्लिङ्गे रूपाणि भवन्ति। बिडौजाः, बिडौजसौ, बिडौजसः, एवं रीत्या रूपाणि भवन्ति। बिडौजस् प्लस् सु इति स्थिते, बिडौजस् धनं सु इति स्थिते विभक्तिकार्यं भवति। बिडौजाः इति एवं रूपम् अत्र अवगन्तव्यम्। अवगतं वा महोदय? भवत्याः कश्चन प्रश्नः आसीत्? आं महोदय। अस्तु। सम्यक्। अग्रिमं शब्दं पश्यामः। कदापि न श्रुतम् एषः। न, अतः तर्हि एव तत्र क्लेशः अस्ति। इन्द्रः मरुत्वत् एते तु श्रुतमेव, परन्तु बिडाजस्। औजाः एवं रीत्यापि भवति। एकवचने अस्ति, बहुवचने अतः बिडौजः। हलन्तसकारान्त बिडौजः हलन्तसकारान्त इति भवति न, बिडौजस् इति रूपमस्ति बिडौजस् प्रातिपदिके। मूलशब्दः। बिडौजाः, बिडौजसौ, बिडौजसः एवं। सकारान्त चन्द्रमाः इति चन्द्रमाः, भवति। चन्द्रमसौ, चन्द्रमसः। चन्द्रमसः, तद्वत् मसः। सत्यं अस्तु अस्तु। सत्यं, सम्यक् स्मृतं भवत्या। अग्रे अस्ति पाकशासनः। तद्विषये किं कथयति पश्यामि। बिडौजाः एतस्य अन्यः अपि व्युत्पत्तिप्रकारः कश्चन अस्ति, पश्यन्तु। सान्तः नाम सकारान्त एष शब्दः। विट्सु प्रजासु। विट् अर्थात् प्रजा अथवा मनुष्येषु वा ओजः नाम बलम् अस्य अस्ति इति बिडौजाः। यथा अत्र उत्तरभारते अतिवृष्टिः भवति, इन्द्रदेवः कुर्वन् अस्ति इति वदति। सर्वत्र नाशः, प्रध्वंसः, पर्वतस्खलनम्, तादृशं बलमपि दर्शयति सः प्रजासु कदाचित्। अस्तु, पाकशासन। पाकस्य, पाकशब्दः दैत्यार्थे अपि अस्ति। दैत्यस्य भेदविशेषः एकः वर्तते। किं कथयति पादटिप्पण्यां? वृत्रभ्रातुरिति मुकुटः। मुकुटाचार्यः कश्चन अस्ति, सः कथयति वृत्रः एकः राक्षसः, तस्य कश्चन भ्राता, तस्य नाम पाकः इत्यपि अस्ति। पाकः इत्यपि पाकक्रिया अपि भवति, भोजननिर्माणक्रिया, परन्तु प्रकृते तु राक्षसः इति मन्यते। तर्हि आम्, कुत्र आस्म? अत्र आयान्तु। दैत्यभेदस्य शासनः। शासनः नाम शासयति, शासु अनुशिष्टौ। नाम तस्य शासनं करोति, नियन्त्रणं करोति, अनुशासनं करोति। पाकाख्यस्य दैत्यस्य स्यात् काचित् पौराणिककथा द्रष्टव्या। तर्हि पाक इति उपपदे शास् इति णिजन्तधातोः उदित् अस्ति, उकारस्य इति संज्ञा नैव। शासनः अत्र भिन्नरीत्या एव साधनीयः।
शासयति इति शासनः। शास धातोः हेतुमतिचैतन्येन णिच् शास इ शासि नन्दिग्रहिपचादिभ्यः ल्युणिन्यचः इत्यनेन ल्यु प्रत्ययः तस्य यु शासि यु अनादेशः योरनाकु शासि अन एणेर्णिट् इत्यनेन णेर्लुक् शास अनशासन सम्यक्। एवं शासनशब्दः साधनीयः यथा भूषणसारे प्रवृत्ता आसीत् खलु चर्चा शेषं भूषयति शेषभूषण तद्वत् अत्रापि तादृशः एव नन्द्यादि न ल्युप्रत्ययः करणीयः। तदनन्तरं षष्ठीसमासः करणीयः पाकस्य शासनं नाम पाकस्य नियन्त्रकः अनुशासको वा सः पाकशासनः इन्द्रः पुराणादिषु तस्य इदं नाम स्यात् द्रष्टव्यं कुत्र इति। सम्यक्। ततः किमस्ति अग्रे वृद्धश्रवाः स्वस्ति न इन्द्र वृद्धश्रवाः आगच्छति खलु वेदमन्त्रे अपि ईश्वरस्यापि नाम अस्ति यत्। अपि च इमानि नामानि सर्वव्यापकस्य ईश्वरस्य कृते अपि सङ्गतानि भवन्ति एव। स्वर्गलोकस्य राजा यः अस्ति तत्कृते तु भवन्ति एव। अस्तु वृद्धेभ्यः शृणोति इति वृद्धश्रवाः श्रवणे इति धातोः सर्वधातुभ्यः असुन् इति औणादिकप्रत्ययः भवति श्रु असुन् असुन् एतस्य अस् अवशिष्यते धातोः गुणः सार्वधातुकारधातुकः इत्यनेन श्रो अस् एचो यवयावः इत्यनेन अवादेशः श्रव अस् श्रवस् तर्हि वृद्ध इति पञ्चम्यन्ते उपपदेषु धातोः असुन् इति शब्दे वृद्धश्रवस् इति शब्दः सिद्धः भवति। वृद्धेभ्यः शृणोति इत्युक्ते किम् अस्ति महोदय? वृद्धः नाम तस्मात् अपि ऊर्ध्वं ये ज्येष्ठाः सन्ति ओ एवम् एवं वा तर्हि सर्वे वृद्धशब्दः वृद्धश्रवाः भवामः वा तर्हि? सर्वेपि वृद्धश्रवसः भवामः। वेदमन्त्रे अपि आगच्छति किल एषः स्वस्ति न शब्दः इन्द्र वृद्धश्रवाः श्रवाः स्वस्ति नः तत्र पूषा। पूषा विश्ववेदाः अस्तु। अन्यानि अपि अन्याः अपि व्युत्पत्तयः सन्ति पश्यामः। तर्हि ब्रह्मणः सकाशात् शृणोति शिवस्य सकाशात् शृणोति कदाचित् विष्णोः सविधे धावति ओ कदाचित् अस्तु अस्तु नारदः एव तस्य वृद्धः भवति आगत्य एवं न एवं करोतु तत् करोतु एवं करोतु तादृशः सः स्वयमपि अत एव सः कुशली राजा अस्ति। अस्तु तर्हि वृद्धश्रवस् इति शब्दः यथा चन्द्रमस् इति भवति तद्वत् रूपाणि भविष्यन्ति। अन्यापि व्युत्पत्तिः अस्ति वृद्धे श्रवसि यस्य सः। ओहो तर्हि श्रवस् कश्चन शब्दः पृथगपि अस्ति पश्यामः कल्पद्रुमः कोऽर्थः श्रवस् श्रवस् कर्णः ओ तथा श्रवस् शब्दः नपुंसकलिङ्गे श्रवः श्रवसि श्रवांसि द्वे कर्णे वृद्धे स्तः तस्य वृद्धे नाम वृद्ध शब्दस्य दीर्घोऽपि अर्थः भवति बृहदपि अर्थः भवति अथवा वृद्धिं प्राप्त प्राप्तवती स्तः श्रवसि यस्य सः अपि वृद्धश्रवाः भवितुमर्हति परन्तु एषा वृद्धिः कया दृष्ट्या तत्तु द्रष्टव्यम्। वृद्धिः अस्ति किल तत्र वृद्धः वृद्धिः अस्ति न वृद्धे वृद्धं वृद्धे वृद्धानि श्रवः श्रवसि श्रवांसि तस्य द्विवचने श्रवसि इत्येतस्य विशेषणमस्ति एतत् किं वृद्धे तर्हि तस् श्रवसशब्दः यदि अत्र करणार्थे एव स्वीकृतः परन्तु वृद्धशब्दस्य अन्योपि अर्थः दृश्यते क्षन्तव्यं श्रवसशब्दस्य अन्येपि अर्थाः सन्ति यथा तत्र धनम् इत्यपि अर्थः अस्ति यशः इत्यपि अर्थः अस्ति अतः तस्य कौचन प्रसिद्धौ प्रसिद्धे केचित् प्रसिद्धे द्वे यशसी स्याताम् एकः यशः एकं यशः द्वितीयं यशः तद्रीत्यापि समन्वयनं भवितुमर्हति अथवा प्रकारद्वयकं तस्य किमपि धनं स्यात् श्रवसिति धनमपि भवति अतः द्रष्टव्यं तत्र पुराणप्रसङ्गे तथा कुत्रचित् सङ्गतिः लभ्यते यदि श्रवसशब्दस्य यं कमपि अर्थं स्वीकृत्य तथापि व्युत्पादयितुं शक्नुमः।
अपरापि व्युत्पत्तिः अस्ति। वृद्धेषु अर्थात् पण्डितेषु श्रवः यशः यस्य, एतत्तु इतोपि सम्यक् अस्ति। सर्वत्र पण्डितेषु तस्य यशः भवत्येव खलु, अतः स वृद्धश्रवाः। एवं काश्चन व्युत्पत्तयः अत्र प्रदर्शिताः। सम्यक् मान्यः? आं महोदय। अग्रे किमस्ति? सुनासीरः इत्यपि अस्ति। तदनन्तरं पुरुहूतः पुरन्दरः। सुनासीरः इति पश्यामि किं कथयति। सुनासीर, पश्यन्तु अत्र अत्र अस्ति, पश्यन्तु णासृशब्दे णोपदेशः एषः धातुः। णोनः इत्यनेन णकारस्य नकारादेशः जायते, ऋकारस्य इति संज्ञया लोपः भवति, नास् इति अवशिष्य। अत्र बाहुलकादीरन् उणादिसूत्रद्वारा ईरन् प्रत्ययः भवति। ईरन् एतस्य ईर इति अवशिष्यते। तर्हि नास ईर, नासीर इति जायते। हम्म? तर्हि नासीर् नाम कर्तृर्थे ईरन् प्रत्ययश्चेत् शब्दं करोति यः सः नासीरः भवति, अथवा यत् तत् नासीरं भवति। तदेव अत्र पश्यन्तु। सुष्ठु, नासीर शब्दस्य अर्थः ज्ञातः खलु। इदं सुनासीरः इति साधनीयं, तत्र प्रादिसमासः अस्ति। सुष्ठु नासीरं, वस्तुतः बहुव्रीहि समासः एव। पश्यन्तु, सुष्ठु नासीरः, सुष्ठु अर्थे सुप्रयुक्तः अस्ति। सुनासीरः, सुष्ठु नासीरं, नासीरम् अर्थात् सेनामुखं, यत् सेनायाः मुखं पुरतः विद्यमानं भागं शब्दं करोति नास्रि शब्दे। यथा भारत माता की जय, अथवा हर हर महादेव इति उक्त्वा आक्रमणं शत्रुषु कुर्वन्ति खलु, तथा तस्यापि काचित् सेना अस्ति देवानां, यः देवसेना काचित् स्यात्, या सेना तथा तत्र शब्दं करोति। अतः सुष्ठु नासीरम् अर्थात् सेनामुखं यस्य, सम्यक्, अथवा सुष्ठु नासीरा नाम अग्रेसरा, अग्रे गच्छति या सेना यस्य, सः अपि सुनासीरः भवति। अतः इन्द्रस्य इदमपि नाम भवत्सु कैश्चित् प्रथमपर्याये श्रुतं स्यात्। मया तु सुनासीरः इति शब्दः तु मया बहुवारं श्रुतः, अर्थचिन्तनं न कृतवान् कदापि। कुत्र कुत्र श्रुतं महोदय? तत्र प्रथमवारं शृण्वन्ति तद् अस्मि। न, मया बहुवारं श्रुतं, कुत्रचित् अष्टाध्याय्यां वा भाष्ये वा अथवा कुत्रचित् आगतम्, अथवा वेदमन्त्र उच्चारणसमये अनुष्ठानादिषु कुत्रचित् आगतम् इति अस्ति, परिचयः तु अस्ति, परन्तु अर्थचिन्तनम् अद्यैव कृतवान् अहम्। अद्य नाम रात्रौ यदा पाठसिद्धतां कुर्वन् आसं, श्वः पठामः इति कृत्वा। अतः सर्वस्यापि शब्दस्य गभीरः कश्चन अर्थः वाङ्मये अस्ति एव। कल्पद्रुमे यदि भवन्तः टैप् कुर्वन्ति तदा सोदाहरणं तत्र ददाति, कुत्र एषः शब्दः उदाहृतः इति। पश्यन्तु, दर्शयामि खलु, अत्र पश्यन्तु। अमरकोशः, अमरकोशः, अस्तु। सुनासीरः, अरे ऐसा मत करो यार, दे दो कुछ तो। शब्दकल्पद्रुमेष शब्द एव नास्ति, तथा कथं भगिनि? अस्तु, अहं दूरवाण्यां पश्यामि। प्रायः शकारः शकारस्य शुना, तथापि अस्ति, सत्यं सत्यं। सुनासीरः, न न, दूरवाण्याम् ऐप् यत्र अस्ति तत्र तु सकारः अपि दृश्यते, सुष्ठु नासीरं। तत्र तेन भागवतस्य उदाहरणं दत्तम् एकं, पठामि श्लोकम्। ततो मिड्वांसमामन्त्र्य सुनासीरा महर्षिभिः, ह? भूयस्तद्देव यजनं समिड्वदे धसो ययुः इति किमपि अस्ति। शकाररूपेण न न, प्रायः तालव्याधिः न स्यात् एषः शब्दः, अत एव अत्र व्याख्याता विशेषेण कथयति। पश्यन्तु किं कथयति। द्विदन्त्यः, अत्र पश्य, नाम सुनासीरशब्दः द्विदन्त्य, द्वौ दन्त्यौ, अन्त्यः कः? सकारः। तालव्यः कः? शकारः। मूर्धन्यः कः? षकारः।
तर्हि द्वौ दन्त्यौ स्तः अस्मिन् शब्दे। कौ तौ? सु एकः, नासीर इत्यत्र सि अपरः। इति भावः। अतः अस्तु, भागवतादिषु अथवा वेदेऽपि प्रयोगाः कृताः सन्ति, कल्पद्रुमे पश्यन्तु, तत्र ज्ञायते। मया दूरवाण्यां दृष्टम्, अत्र ऐप् मध्ये तु कदाचित् ऐप् अप्डेट् न स्यात्, भवितुमर्हति, तत्र यतः कार्यं कुर्वन्तः स्मः वयम् इतोपि। अच्छा जी, अवगतं वा? सम्यक् अवगतं। यत् पुरुहूतः, तत् किं कथयति? पुरुहूतः पश्यन्तु, पुरुशब्दः प्राचुर्यार्थे अस्ति। प्राचुर्यं नाम प्रभूतम्। हूतम् आह्वानं यज्ञेषु अस्य। ॐ इन्द्राय स्वाहा, इदमिन्द्राय इदन्न मम। प्रायशः भारते विश्वे वा प्रतिदिनम् अग्निहोत्राणि जायन्ते। प्रतिदिनं तस्य आह्वानं भवति, इन्द्रनाम्ना आहुतिः तत्र भवत्येव। अतः प्रचुरं हूतं, पर्याप्तं तत्र। हूतं नाम आह्वानं। ह्वेय धातोः क्तान्तप्रयोगः सिद्धः भवति। कः? हूतधातु। एतत् अस्माभिः दूराद्धूते च इत्यत्र पठितमासीत्, भवन्तः स्मरेयुः यैः पठितम्। पुरुशब्दः पर्याप्त्यर्थे भवति। पृधातोः औणादिककुप्रत्ययान्तः सिद्ध्यति, अग्रे आगमिष्यति। प्रचुरं प्रभूतं नाम अत्यधिकम् आह्वानं, पर्याप्तम् आह्वानं यस्य भवति सः पुरुहूतः भवति। सम्यक् बहुव्रीहिः अत्र अस्ति। अन्यदपि किमपि भवति, पूरूणि हूतानि, नाम पर्याप्तानि बहूनि हूतानि नामानि। हूतशब्दः नामार्थे अपि स्वीकृतः अस्ति। यस्य सः पुरुहूतो भवति। एवं खलु मान्यः? पुरु इति प्रातिपदिकं किम् अस्ति पुरु महोदय? पुरु, उकारान्तः एव। ओ, पुरु इति बाहुल्यर्थे अस्ति वा? हाँ, प्राचुर्यार्थे। प्राचुर्। आधिक्ये, बाहुल्ये। पुरन्दरः इति अस्ति, पश्यन्तु। हा, सत्यं। तत्र कथयति पुरोः, पुरः, अरीणा। पुरुशब्दः अस्ति अत्र। पूः पुरौ पुरः। शत्रुर्थे नगरी अर्थे अपि भवति। यतः ह्यः एव आगतं खलु कौमुदीकक्षायाम्, अन्तरायां पुरी, तत्र तु आम्, नगरी अर्थः। पुः अस्ति, तत्तु पूः अस्ति किल महोदय? न, एतदपि, एतत् षष्ठी एकवचनमस्ति एतत्, पुरः। ओ, अस्तु। पूः पुरौ पुरः, पुरः। तर्हि पुरुशब्दः शत्रोः अर्थे अपि अस्ति क्वचित् इति व्याख्यातुः अनया व्युत्पत्त्या ज्ञायते। यतः पुरः, सः पुरः इति षष्ठ्यन्तस्य पर्यायशब्दं कथयन् अस्ति, अरीणाम्। न न न न, तथा नास्ति, तथा नास्ति। अहं सम्यक् न वदन् अस्मि, सम्यक् पुर् वदामि। एतत् प्रातिपदिकम् न न, अस्ति वा? सम्यक् वदामि। अरीणां पुरः धारयति नाम ये शत्रवः सन्ति। अतः तथा बोधः मास्तु, मम एव अन्यथा बोधः आसीत्, सः सम्यक् करणीयः। अरीणां पुरः नाम अरीणां याः नगर्यः वर्तन्ते, दैत्यानां, ताः नगर्यः धारयति। दृङ् धातुः विदारणार्थकः। अतः पुर इति, पुरन्दरः, पुर इति पुरस्, क्षन्तव्यं, पुर इति रेफान्तशब्दः। पुर इति पुर इति उपपदे दृङ् विदारणे इति धातोः कृदन्तेषु अस्माभिः सूत्रं कृदन्तकक्षायां पठितमासीत्। वंशी महोदये भवती स्मरेत्। पूः सर्वयोर्दारिसहोः इत्यनेन खच् प्रत्ययः भवति। आम् आम् महोदय। तर्हि पुर् इति उपपदे दारि नाम दृधातोः णिजन्तः प्रयोगः एषः। दृ णिच्, णिचः इ अवशिष्यते। अचन्यणिति इत्यनेन दृ इत्यत्र ऋकारस्य वृद्धिः भवति उरणरपरः इत्यनेन। दार इ, दारि। तर्हि पुरदारि खच्, खचः अ अवशिष्यते, पुरदारि अ। ततः खचि ह्रस्वः इत्यनेन दारि इत्यत्र आकारस्य ह्रस्वः भवति, पुर दर अ। तर्हि पुर इत्यत्र रेफस्य अमन्तत्वं निपात्यते। स्मरति खलु वंशी महोदय? वाचञ्यं आम् पुरन्दरौ च इत्यनेन पुर एतस्य पुरम् इति क्रियते, अमन्तत्वेन निपातनं भवति। पुरं दर, तदनन्तरं मकारस्य अनुस्वारः भवति, नश्चापदान्तस्य जलि इत्यनेन
अनुस्वारस्य ये परसवर्णः इत्यनेन परसवर्णत्वेन न नकारः लभ्यते पुरन्दर विभक्तिकार्ये कृते पुरन्दरः नाम अरीणां शत्रूणां पुरः याः वर्तन्ते ताः विदारयति नाशयति इति कृत्वा वावसाने क्षन्तव्ये किमस्ति तद् वावसाने न न पदान्त अनुस्वारस्य ये पदान्ताद्वा इत्यनेन विकल्पेन परसवर्णः भवति अतः अनुस्वारोऽपि भवितुमर्हति अत्र नकारोऽपि मध्ये भवितुमर्हति पुरन्दरः इति एवं प्रयोगः सिद्धः भवति सद्यः अस्माकम् एका कृदन्तकक्षा अपि प्रचलति तत्र प्रायः केभ्यश्चित् पाठेभ्यः पूर्वम् एषः विचारः जातः आसीत् स्पष्टं वा मान्यः अस्तु स्पष्टं यदि तर्हि वयं मङ्गलमुखेन अद्यतनी एतेन पुराण ज्ञानमपि भवति यतोहि तत्र निश्चयेन तर्हि कोऽपि प्रश्नः यदि नास्ति वयं मङ्गलं कुर्मः ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य अस्माकं क्रमे एषः ४४ पाठः सम्पन्नतामगात् अग्रिमे पाठे अग्रिमम् इन्द्रपर्याय शब्दश्लोकं पुरस्कृत्य उपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः शुभदिनं सर्वेषां भवतु इति कामये